ओम मुनित्रयीं नमस्कृत्य उक्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र द्विरुक्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र प्रथमः पाठः गतपाठः प्रवृत्तः। अस्य प्रथमस्य पाठस्य आरम्भे अस्माभिः सूत्रं पठितं सर्वस्य द्वे इति अधिकारसूत्रं भवति। तत्र पदस्य इति अग्रिमः अधिकारः अस्मिन् पादे यत्र आरब्धः भवति ततः पूर्वम् अयम् अधिकारः भवति। नाम अस्य अधिकारसूत्रस्य क्षेत्रं ततः पूर्वं भवति इति। ततः तत्र अस्य सूत्रस्य विषये अस्माभिः विशेषाः अपि केचन पठिताः। नाम प्रकृते तत्र सर्वशब्देन किं ग्राह्यं, सर्वशब्देन तत्र स्वं रूपं ग्राह्यम् अथवा तत्र किमपि पदं ग्राह्यम् इति चेत् तत्र पदस्य एव ग्रहणं भवति। पदस्य यावन्तः अपि वर्णाः भवन्ति तावतां सर्वेषामपि तत्र द्वित्वं भवति इति तस्य अर्थः अस्माभिः दृष्टः। तच्च नित्यवीप्सयोः इति सूत्रस्य व्याख्यावसरे व्याख्यात्रा सर्वमपि सप्रमाणं स्पष्टीकृतं। तदनन्तरं नित्यवीप्सयोः इति अग्रिमं सूत्रम् अस्माभिः तत्र पठितं। तत्र आभीक्ष्ण्ये वीप्सायां च द्योत्ये पदस्य द्विर्वचनं स्यात् इति सूत्रस्य अर्थः अस्माभिः दृष्टः। तत्र नित्यम् इत्यनेन नित्यत्वं विवक्षितं भवति। तच्च आभीक्ष्ण्यम् इति भवति इति भाष्ये उच्यते। तस्यापि सरलतया अर्थः अस्माभिः दृष्टः पौनः पुण्यम् इति। ततः व्याप्तुमिच्छा वीप्सा भवति, व्याप्तिप्रतिपादन इच्छा वा इति तत्र अस्माभिः अर्थः दृष्टः। अर्थात् सम्पूर्णतया कश्चन सम्बन्धविशेषः। तत्र सर्वस्य कस्यचित् पदस्य स्थाने यौ द्वौ आदेशौ भवतः तौ नाम द्वित्वत्वेन यद्वयम् आगच्छति तयोः आदेशः इति व्यवहारः भवति। नायम् उच्चारणपक्षः अपि तु अयम् आदेशविषयः भवति। नाम अत्र आदेशत्वं विवक्षितं भवति इति तत्र अस्माभिः पठितम्। अपि च आभीक्षणविषये तत्र विशेषः कः? नाम आभीक्ष्ण्यं तिङन्तेषु अव्ययसंज्ञकेषु एव च। नाम तिङन्तेषु अव्ययसंज्ञककृदन्तेषु च पौनः पुण्यनिमित्तकं दुर्वचनं भवति, न अन्यत्र। वीप्सानिमित्तकं दुर्वचनं तु अन्यत्रापि भवितुमर्हति। तत्सम्बन्धीनि उदाहरणानि तु अस्माभिः अग्रे द्रष्टव्यानि वर्तन्ते। समीचीनं। ततः तत्र पचति पचति, भुक्त्वा भुक्त्वा, पुनः पुनः पक्त्वा, पुनः पुनः पाकं करोति इति पचति पचति इत्यस्य अर्थः। भुक्त्वा भुक्त्वा, पुनः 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 खादित्वा इति अर्थः। पुनः पुनः भोजनं कृत्वा इति अर्थः। आभीक्ष्ण्यार्थः इति भावः। एतदुदाहरणद्वयं दृष्टं। गतपाठे व्याख्यायाः
पङ्क्तयः अन्ते इत्थं लक्षिताः, इत्थं पठिताः। अव्ययकृत्स्वपि क्त्वातुमुन्नादिषु क्रिया प्राधान्यम् अव्ययकृतो भावे इत्युक्तेः। तथा च तिङन्तेषु अव्ययसंज्ञककृदन्तेषु च पौनःपुण्यनिमित्तकद्विर्वचनं नान्यत्र इत्यर्थः। तथैवोदाहरति पचति पचति भुक्त्वा भुक्त्वा इति। इदानीं तत्र वीप्सार्थे उदाहरणम् अग्रे उच्यमानं वर्तते। कथयति वीप्सायां मूले उक्तं खलु वीप्सायाम् उदाह्रियते इति शेषः। नाम वीप्सायाम् अधुना अत्र उदाहरणं प्रस्तुमः इति मूलकारस्य अभिप्रायः। तत्र उदाहृतं वृक्षं वृक्षं सिञ्चति। तत्र वृक्षं वृक्षं सिञ्चति। वृक्षम् इति वस्तुतः पदं भवति अत्र चिन्तयन्तु कस्मिंश्चित् उद्याने 50 वृक्षाः वर्तन्ते। तत्र कृत्सनमपि वृक्षं सिञ्चति इति भावः। तदेव कथयन्नस्ति अग्रे कृत्सनं वृक्षम् इत्यर्थः। लक्षणेऽर्थं भूताख्यानभागवीप्सासु प्रतिपर्यनवः इति तत्रापि एतादृशी वीप्सा अस्माभिः दृष्टा आसीत्। भवन्तः स्मरेयुः कारकेषु। समीचीनं। तर्हि किमुच्यते? कृत्सनं वृक्षम् इत्यर्थः। नाम समग्रम् अपि वृक्षम् अस्मिन् उद्याने अथवा क्वचित् विद्यमानं सिञ्चति, जलेन तत्र सेचनं करोति, जलं ददाति। कथयति अत्र प्रकृत तद्वाटिकागतवृक्षकार्त्स्न्यं गम्यते। नाम तत्र तदेव उक्तमेव खलु, उद्याने वा अथवा वाटिकायां वा यावन्तोपि वृक्षाः वर्तन्ते, 20 वा 50 वा 100 वा, तत्र कार्त्स्यं नाम वृक्षकार्त्स्यम् अर्थात् सर्वेपि वृक्षाः ये वर्तन्ते तान् सर्वान् अपि सिञ्चति इति भावः। अतः एतादृश वीप्सार्थे गम्यमाने प्रकृते वृक्षम् इति द्वितीयान्तस्य द्वित्वं भवति। एवं खलु केन नित्यवीप्सयोः इत्यनेन वीप्सार्थे गम्यमाने। अग्रे कथयति जगति तलस्थितकृत्सनवृक्षसेचनस्य, तत्र एकारः अपि अस्ति, सेचनस्य अशक्यत्वात्। नाम कोऽपि जनः जगति विद्यमानाः सन्ति यावन्तोपि वृक्षाः तान् सर्वान् अपि सिञ्चेत् इति तु न भवितुमर्हति खलु। तेषां नाम गत्वा तत्र सेचनक्रियां कुर्यात् इति तु न भवितुमर्हति खलु। आम्, यदि समग्रविश्वरूपिण्याः वाटिकायाः मेघदेवः युगपते एकस्मिन्नेव काले आगत्य वर्षणं कृत्वा सेचनं करोति, सः विषयः भिन्नः। परन्तु तथापि न दृश्यते। युगपदेव वृष्टिः क्वापि न सम्भवति। पृथिव्यां कदाचित् क्वचित् वृष्टिमयं वातावरणं भवति, अन्यत्र तच्च न भवति। क्वचित् हिमपातः भवति, क्वचित् वृष्टिपातः भवति। सम्यक्। अग्रे कथयति सर्वशब्दस्य कार्त्स्न्यवाचित्वेऽपि न द्वित्वम् इति अनुपदमेव यथा स्वे यथा यथम् इत्यत्र वक्ष्यते। सर्वशब्दः यः वर्तते सः कार्त्स्न्यवाचकः वर्तते।
सर्वस्य द्वे इत्यत्र सर्वशब्दः पठितः खलु। सः सर्वशब्दः, यद्यपि तत्र सर्वस्य अर्थः नाम सर्वशब्दः इति न, एवं खलु, नाम समग्रस्य नाम पदे यावन्तोऽपि वर्णाः सन्ति तेषां सर्वेषामपि द्वित्वं भवति इति। तथापि यः सर्वशब्दः वर्तते कार्त्स्यवाचकः, कार्त्स्यवाचित्वेपि नाम तस्य कार्त्स्यवाचित्वेपि द्वित्वं न भवति, न द्वित्वम् इति अनुपदमेव, नाम अग्रे यथा स्वे यथा यथमिति सूत्रम् अस्माभिः पठिष्यते तत्र वक्ष्यते, तर्हि तत्रैव वयमपि द्रक्ष्यामः। समीचीनम्, अस्तु अग्रे कथयति वृक्षं वृक्षम् इत्यत्र कार्त्स्न्यावगमे अपि, नाम कार्त्स्न्यस्य नाम समग्रतायाः अवगमने सत्यपि प्रत्येकनिष्ठम् एकत्वम् एव भासते। कार्त्स्न्यस्य अवगमनं नाम सर्वेषां वृक्षाणां बोधः तत्र जायते, तथापि प्रत्येकनिष्ठम् एकत्वम् आदाय तथा प्रयोगः क्रियते। वृक्षं वृक्षं सिञ्चति, वृक्षास्तु बहवः सन्ति, तर्हि एकवचनत्वेन कुतः उच्यते इति जिज्ञासायाम् अयम् अत्र सिद्धान्तः अथवा इदं समाधानम् उच्यते। कार्त्स्न्यस्य अवगमेपि प्रत्येकनिष्ठम् एकत्वं तत्र प्रयुज्यते, नाम प्रतिवृक्षं, तत्र यावन्तोऽपि वृक्षाः सन्ति प्रतिवृक्षं विद्यमानम् एकत्वं पुरस्कृत्य वृक्षं वृक्षं सिञ्चति इति कृत्वा कार्त्स्न्यं विवक्षितं भवति इति भावः। न तु बहुत्वं, बहुत्वं तु न इति। यतः एकस्मिन् समये एकः एव वृक्षः जलसेचनक्रियया अस्माभिः आकारयितुं शक्यः, परन्तु उद्याने विद्यमानान् सर्वान् वृक्षान् तथा सिञ्चति। अतः तत्र वीप्सायां वृक्षं वृक्षं सिञ्चति इति एकवचनत्वेन कार्त्स्न्यावगमः भवति इति भावः। अतो न बहुवचनम्, अतः बहुवचनम् अत्र न प्रयुज्यते। कुतः? अत्र लिङ्गमपि प्रस्तौति। एकैकस्य प्राचाम् इति लिङ्गाच्च, सूत्रकारस्य प्रयोगः वर्तते एकैकस्य प्राचाम्। एकैकस्य, पश्यन्तु, एकवचनेन प्रयोगः कृतः वर्तते। गुरोरनृतो नन्त्यस्याप्यैकैकस्य प्राचां, तत्र एकैकस्य नाम एतादृशवीप्सायां गम्यमानायां तत्र एकत्वं दृश्यते इति सूत्रकारेण स्वयं प्रयोगः कृतः वर्तते। अग्रे कथयति सर्वस्य इत्यभावे सर्वस्य द्वे इति, तत्र सर्वस्य इति नोच्येत यदि वृक्षाभ्यामित्यादौ, वृक्षाभ्याम् इति समग्रं पदं वर्तते एकं, स्वादिषु सर्वनामस्थाने इति पदत्वम् अवलम्ब्य, एवं खलु, नाम वृक्ष इत्यस्य भ्यामि परतः एवं खलु, तत्र पदत्वं भवति स्वादिषु सर्वनामस्थाने, पदत्वम् अवलम्ब्य प्रकृतिभागमात्रस्य द्विर्वचनं स्यात्, एवं खलु। तर्हि वृक्षाभ्याम् इत्यस्यैव द्वित्वं स्यात्। यदि सर्वस्य द्वे इति अधिकारे सर्वस्य इत्यस्य ग्रहणं न क्रियेत तर्हि एवं खलु। अग्रे कथयति कृते तु सर्वग्रहणे, नाम यदा तु सर्वग्रहणं कृतं भवति तत्र तदा तु पदावयवत्व अनाक्रान्तस्य एव कृत्सन अवयवोपेतस्य पदस्य द्वित्वम् इत्यर्थलाभान्न दोषः। सर्वग्रहणं यदि क्रियते तर्हि तु पदा नाम कृत्सन अवयवोपेतस्य पदस्य द्वित्वं भवति,
तत्रापि कीदृशस्य पद अवयवत्व अनाक्रान्तस्य एव, नाम पदस्य अवयवत्वानाम् आक्रान्तत्वं न स्यात्, नाम पदे अपि विद्यमानः भागविशेषः प्रकृतिभागः तस्य एव द्वित्वं भवतु इति न। कृत्सनस्य पदस्य समग्रस्यापि पदस्य तत्र द्वित्वं भवति। तदर्थं सः तादृशः सोऽयं सिद्धान्तः अत्र सर्वस्य इति पदस्य ग्रहणात् ज्ञायते इति भावः। अतः दोषो न भवति इति। सम्यक् अग्रे कथयति। पदस्य इति किं नाम पदस्य इति स्वीकृतं खलु षोडशात् सूत्रात्, तावद्दूरादपि पदस्य इति अत्र अपकर्षणेन स्वीकृतं। तत् कुतः कथयति। वाक्यस्य मा भूत्, समग्रस्य वाक्यस्यापि द्वित्वं यथा न स्यात्, केवलं पदस्य एव, एवं खलु इति एतावान् विशेषः नित्यवीप्सयोः इति सूत्रे भवति। सम्यक्। एवम् अग्रे अग्रे विशिष्टाः अर्थाः वक्ष्यन्ते। तेषु विशिष्टेषु अर्थेषु प्रकृते द्वित्वव्यवस्था अस्माभिः ज्ञास्यते। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रे च सूत्रं वर्तते परेर्वर्जने इति। अस्य सूत्रस्य पदच्छेदम् आदौ पश्यामः। परेः षष्ठ्यन्तं भवति, षष्ठीविभक्तेः एकवचनान्तम् इदं पदं भवति। वर्जने इति तत्र सप्तम्यन्तं भवति, सप्तमीविभक्तेः एकवचने भवति। एवं खलु। आम्। सर्वस्य द्वे इत्यस्य अधिकारः अत्र वर्तते। कथयति व्याख्याता। वर्जने वर्तमानस्य परि इत्यस्य द्वे स्तः इत्यर्थः। वर्जनार्थे यः परि इति भवति तस्य द्वित्वं भवति इति। तत्र उदाह्रियते परिपरिवङ्गेभ्यः वृष्टः इति मूले पश्यन्तु। साक्षात् उदाहरणमेव दत्तं। परिपरिवङ्गेभ्यः वृष्टो देवः। कः देवः नाम कः? पर्जन्यः, मेघः। कथयति अपपरिवर्जने इति परिः कर्म प्रवचनीयः। एतेन परि इत्यस्य कर्मप्रवचनीयसंज्ञा भवति। तच्च अस्माभिः पूर्वं वर्जनार्थे कर्मप्रवचनीयसंज्ञा उक्ता। कथयति पञ्चम्यपाङ् परिभिः इति पञ्चमी, अतः एव तत्र उदाहरणे वङ्गेभ्यः इति पञ्चमी श्रूयते। अतः परिपरिवर्जने वृष्टो देवः इत्येवं रीत्या तत्र द्वित्वं भवति। केन? परेर्वर्जने इत्यनेन। अग्रे कथयति परिहरेः संसारः इत्यत्र तु परेरसमासे इति वक्तव्यम् इति वार्तिकान्नद्विर्वचनम्। कश्चन प्रयोगः परिहरेः संसारः। कथयति इत्यत्र तु परेः असमासे इति वक्तव्यम्। अत्र नाम हरेः इति पञ्चम्यन्ततया श्रूयते। परि इत्यस्य कर्मप्रवचनीयसंज्ञा अपि वर्तते, परन्तु परेः असमासे इति वक्तव्यं। नाम परि इत्यस्य असमासे कर्मप्रवचनीयसंज्ञायाः निषेधः वक्तव्यः इति विवक्षा स्यात् वा? एतद् वार्तिकं द्रष्टव्यं, भाष्ये स्यात्।
इति वार्तिकात् न द्विर्वचनं, नाम परिपरिहरेः इत्यत्र द्विर्वचनं न भवति। यदि तु परेः असमासे द्विर्वचनं भवति, नाम समासे द्विर्वचनं न भवति, तर्हि परिहरेः इत्यत्र समासः न दृश्यते खलु। व्याख्यात्र यदुच्यते परिहरेः, यदि असमासे एव द्विर्वचनं भवति इति यदि वार्तिकस्य अर्थं कुर्मः, परेः असमासे इति वक्तव्यं, किं वक्तव्यम् इति न ज्ञायते खलु। नाम द्वित्वं वक्तव्यम् इत्येव खलु। असमासे नाम समासरहितस्थले एव द्वित्वं वक्तव्यं। तर्हि परिहरेः संसारः इत्यत्र यथा द्वित्वनिषेधः अथवा असमासे द्वित्वम् उच्यमानं वर्तते, न, परन्तु द्वित्वं न भवति इति खलु उच्यमानं वर्तते। इति वार्तिकात् द्वित्वं न इति खलु उच्यमानं वर्तते। अतः परेः असमासे इति वक्तव्यमिति वार्तिकात् परिहरेः संसारः इत्यत्र द्वित्वं न भवति इत्युच्यते खलु। कुतः असमासः वर्तते। तर्हि तद्वत् परिपरिवङ्गेभ्यः देवः वृष्टः इत्यत्रापि समासः नास्ति खलु। अतः एतद् वार्तिकविषये इतोपि ज्ञेयं वर्तते। मूले इदं वार्तिकं नोक्तं, भाष्ये इदं वार्तिकं सकृत् द्रष्टव्यं स्यात्। तत्त्वबोधिनिकारः किमपि कथयन्नस्ति वा इति पश्यामः। परेर्वर्जने अत्र वार्तिकं परेरसमासे नेह परित्रिगर्तं वृष्टो देवः। सम्यक् सम्यक्, इदानीं स्पष्टं जातं। परित्रिगर्तं समस्त उदाहरणं खलु दातव्यं। बालमनोरमाकारेण उदाहरणं सम्यक् न दत्तं, न युज्यते इति मम भाति। कथं परिहरेः इति तर्हि असमस्त नाम समासरहितम् उदाहरणं यच्छन्नस्ति, वा न वा? अतः प्रकृते तत्त्वबोधिनिकारेण स्पष्टं तत्र उक्तं वर्तते। किं? परित्रिगर्तं वृष्टो देवः इति। अत्र समासः वर्तते। अतः असमासे द्वित्वं न भवति, अङ्गीकुर्मः। परन्तु बालमनोरमाकारेण यदुदाहरणं दत्तं तद् नितान्तं भ्रामकं वर्तते। अतः तत्यज्यतां तद्दृष्ट्वा परेरसमासे इति वक्तव्यमित्यस्य वार्तिकार्थं तत्त्वबोधिन्यां दत्तम् उदाहरणम् अवलोक्यताम्, इतोपि विस्तारार्थं महाभाष्यम् उद्घाट्यतां, तावदेव। अस्तु, मूले तावत् समासस्य विषयस्तु नास्ति, अतः द्वित्वं भवति। परिपरिवङ्गेभ्यः वृष्टः देवः इति। सम्यक्, तत्रैव उक्तवान् मूले किं? वङ्गान् परिहृत्य इत्यर्थः। नाम वङ्गदेशे वर्षणं न जातं, वङ्गदेशं परितः अन्यत्र सर्वत्रापि वर्षणं जातम् इति भावः। अतः अत्र एतादृशवृष्टिवर्जन अर्थे परि यः प्रयुक्तः तस्य द्वित्वं भवति इति भावः। अस्तु, अत्र वार्तिकं मूले पठितं परेर्वर्जने वा वचनम् इति। एवं खलु। नाम परेः वर्जनार्थे विकल्पेन वचनं कर्तव्यं, कस्य? द्वित्वस्य। अतः परिवङ्गेभ्यः इत्यपि प्रयोगः पक्षे भविष्यति। परिपरिवङ्गेभ्यः इत्यपि परिवङ्गेभ्यः इत्यपि प्रयोगः तत्र भवत्येव। उभयथापि प्रयोगोऽयं न दुष्यति। समीचीनं। ततः एवम् अस्मिन् सूत्रे तावत् एतावानेव विशेषः भवति। इदानीम् अत्र अग्रिमं सूत्रं पठामः। तच्च भवति एवम्। उपर्यध्यधसः सामीप्ये इति।
प्रथमं पदं सूत्रे भवति उपर्यध्यधसः इति, द्वितीयं पदं भवति सामीप्ये इति। प्रथमं पदं षष्ठ्यन्तं भवति, षष्ठीविभक्तेः एकवचनान्तं। सामीप्ये इति तु सप्तम्यन्तं भवति। समीचीनम्। उपरिश्च अधिश्च अधश्च उपर्यध्यधस् तस्य उपर्यध्यधसः समाहारद्वन्द्वसमासः भवति। समाहारद्वन्द्वसमासपदात् षष्ठ्यन्तं पदम् इदं भवति। सामीप्येति तु सप्तम्यन्तम् अस्त्येव। सर्वस्य द्वे इत्यस्य च अधिकारः वर्तते। एवं किल। कोऽर्थः व्याख्यातारं पश्यन्तु। उपरि अधि अधः एतेषां द्वे स्तः सामीप्ये गम्ये इत्यर्थः। नाम सामीप्ये गम्यमाने एतेषां द्वे भवतः। अग्रे कथयति सामीप्यञ्च उपर्युपरि ग्रामम् इत्यत्र अधो अधः लोकम् इत्यत्र च देशतः अध्यधि सुखम् इत्यत्र तु कालतः इति ज्ञेयम्। नाम उपरि उपरि ग्रामम् इत्यत्र, अपि च अधोऽधः लोकम् इत्यत्र देशतः सामीप्यम् अवगन्तव्यम्। अधि अधि इत्यस्य प्रयोगसन्दर्भे अधि अधि सुखम् इत्यत्र तु कालतः सामीप्यं ज्ञेयम् इति। नाम देशार्थगतं सामीप्यं कालगतं सामीप्यं च तत्र तत्र अत्र बोध्यम् इति भावः। समीचीनम्। उदाहरणानि पश्यामः। तत्र प्रथमम् उदाहरणं वर्तते उपर्युपरि ग्रामम् इति। तर्हि अत्र सामीप्यार्थः वर्तते, अतः उपरि इत्यस्य द्वित्वं भवति। उपरि उपरि ग्रामम् अर्थात् अयं ग्रामः वर्तते, अस्मात् ग्रामात् अथवा अस्य ग्रामस्य उपरिष्टात् इतोपि एकः ग्रामः वर्तते। उपरिष्टात् नाम अस्मात् अग्रे इतोपि एकः ग्रामः वर्तते। अतः इतः अग्रे भवान् गच्छति यदि, अथवा इतः ऊर्ध्वम् इतः उपरि यदि भवान् गच्छति, तर्हि तत्र ग्रामाः वर्तन्ते। उपरि इत्यस्य अयमर्थः नाम शिरसः उपरि आकाशे एव इति अर्थः न। उपरिष्टात् ऊर्ध्वं नाम इतः अग्रे इत्यपि अर्थः तत्र स्वीक्रियते। समीचीनम्। तत्र उक्तं ग्रामस्य उपरिष्टात् समीपे देशे इत्यर्थः। नाम अयं ग्रामः अस्य उपरिष्टात् समीपस्थः देशः, तत्रापि ग्रामः एव वर्तते इति भावः। तर्हि प्रकृते भवन्तः द्वितीयां स्मरेयुः। उपर्युपरि ग्रामं कथं द्वितीया वर्तते इति चेत् तत्र उभसर्वतसोः कार्याधिकुपर्यादिषु त्रिषु द्वितीयां रेडितान्तेषु ततोऽन्यत्रापि दृश्यते इति वयं कारकेषु पठितवन्तः द्वितीयाविधानम्। अतः इदमपि भवतां स्मृतं स्यात्। एवं खलु। अतः ग्रामम् इति द्वितीया श्रूयते। अग्रे उदाहरणमस्ति अध्यधिसुखम्। कोऽर्थः? सुखस्य उपरिष्टात् समीपकाले दुःखम् इत्यर्थः। सुखस्य समीपे एव दुःखमपि वर्तते। अधुना सुखमस्ति चेत् निश्चयेन अग्रिमे एव तत्र कालविशेषे भवतः दुःखमपि लप्स्यते। अतः सर्वस्यामपि स्थितौ समत्वेन स्थातुं
तादृशानि उत्तमानि कर्माणि कर्तव्यानि। यद्यपि उत्तमकर्मोपदेशः अत्रत्यं कार्यं नास्ति द्वित्वपक्षे, अत्र तु आम् एवं द्वित्वं भवति अस्मिन् अर्थे तावदेव। अधोऽधो लोकम् इत्यस्ति अग्रे। कोऽर्थः? लोकस्य अधस्तात् समीपे देशः इत्यर्थः। एवं खलु। लोकस्य अधस्तात् समीपे एव कश्चन देशविशेषः अपि वर्तते। अधोऽधो लोकम्। अत्र सर्वत्रापि अधि अधि अधः अधः, उपरि उपरि, एतेषु सर्वेषु अपि उदाहरणेषु उपर्यध्यधसः सामीप्ये इत्यनेन सूत्रेण सामीप्ये गम्यमाने द्वित्वं भवति। अयमेव विशेषः। समीचीनम्। एतावानेव विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रे सूत्रं भवति वाक्यादेरामन्त्रितस्यासूयासम्मतिकोपकुत्सनभर्त्सनेषु। एवं खलु। तर्हि तत्र अस्य सूत्रस्य आदौ पदपरिचयं प्राप्नुमः, विग्रहं च जानीमः। अत्र प्रथमं पदं भवति वाक्यादेः, षष्ठी विभक्तिः अत्र भवति। द्वितीयं पदं भवति तत्र असूयासम्मतिकोपकुत्सनभर्त्सनेषु इति। नैव, द्वितीयं पदं तु आमन्त्रितस्य इति भवति। द्वितीयं पदं किम्? आमन्त्रितस्य, षष्ठ्यन्तं तदपि। तृतीयं पदं भवति किम्? असूयासम्मतिकोपकुत्सनभर्त्सनेषु इति तृतीयं पदं भवति। सप्तम्यन्तं च इदं पदं भवति। सप्तमी विभक्तेः बहुवचनान्तं। सर्वस्य द्वे इति अनुवर्तते एव। विग्रहः द्रष्टव्यः। वाक्यस्य आदिः वाक्यादिः, तस्य वाक्यादेः इत्थं षष्ठी तत्पुरुषः। असूया च, सम्मतिश्च, कोपश्च, कुत्सनञ्च, भर्त्सनञ्च, तेषाम् इतरेतरयोगद्वन्द्वः अत्र भवति। असूयासम्मतिकोपकुत्सनभर्त्सनानि तेषु, असूयासम्मतिकोपकुत्सनभर्त्सनेषु। कोऽर्थः सूत्रस्य इति चेत् वाक्यस्य आदौ, वाक्यादेः आमन्त्रितस्य, तत्र सम्बोधनान्तं यत् पदं भवति तस्य सामन्त्रितम् इत्यनेन आमन्त्रितसंज्ञा उच्यते। सम्यक्। तर्हि तदेव वाक्यस्य आदौ यत् आमन्त्रितं पदं वर्तते, नाम सम्बोधनवाचकं यत् पदं वर्तते, तस्य द्वित्वं भवति। यदि वाक्ये तत्र असूयार्थः गम्यमानः भवति, अथवा सम्मत्यर्थः गम्यमानः भवति, अथवा कोपार्थः गम्यमानः भवति, अथवा कुत्सनार्थः गम्यमानः भवति, अथवा भर्त्सनार्थो वा तत्र गम्यमानः भवति, तदा सम्यक्। अधुना पश्यामः किं कथयति व्याख्याता। कथयति द्वे स्तः इति शेषः, नाम द्वित्वं भवति। कस्य भवति? तदुक्तमेव, सूत्रार्थः अस्माभिः उक्तः एव। कथयति यद्यपि कोपात् भर्त्सनं, सूत्रे पश्यन्तु, कोपशब्दः अपि वर्तते, भर्त्सनम् इत्यपि वर्तते। तर्हि कथयति कोपात् भर्त्सनम्, असूयया कुत्सनं। सूत्रे असूया विषयोऽपि वर्तते, कुत्सनविषयोऽपि वर्तते। नाम कोपात् भर्त्सनार्थः असूयया कुत्सनार्थः गम्यमानः भवति, तथापि
विनापि कोपासूये नाम यत्र कोपः नास्ति असूया अपि नास्ति भर्त्सनकुत्सनयोः शिष्यादौ सम्भवात् नाम भोः आवश्यकं नास्ति यत् कोपादेव भर्त्सनं भवति, आवश्यकं नास्ति यत् असूयया एव तत्र कौत्स्यप्रवृत्तिः जायेत, कुत्सनता अथवा कुत्सनं तत्र भवेत्। गुरुः शिष्ये कोपं प्रकटयति, परन्तु भर्त्सनं तद् न भवति। तथा न, शिष्यः गुरुः शिष्यस्य भर्त्सनं करोति परन्तु कोपः तत्र न भवति। तत्तु तस्य तदेव तस्य भीतिः भवतु, एषः पठने लग्नः भवतु, लक्ष्याच्युतः न भवतु, एतदर्थं कोपः तेन कृत्रिमः कोपः प्रदर्श्यते। सः शिष्यस्य निन्दां करोति, सर्वेषां पुरतः सम्यक्तया निन्दां करोति, धूर्तः न पठति अथवा परिश्रमम् एव न करोति इति क्रियमाणं तत्र परिश्रमं कुर्वन् अस्ति यदि तादृशम् अपि तत्र तस्य निन्दनं करोति, परन्तु असूयया निन्दनं नास्ति, अस्य अहङ्कारः यथा न जायेत तदर्थं निन्दनं करोति। कथयति शिष्यादौ सम्भवात् नाम एतादृशं भर्त्सनं यत्र कोपः न भवति, एतादृशं कुत्सनं यत्र असूया न भवति, तत्रापि द्वित्वं भवतु इत्येतदर्थं पृथग्ग्रहणम्, अर्थात् कोपः पृथग्गृहीतः, भर्त्सनं पृथग्गृहीतम्, असूया पृथग्गृहीतं, कुत्सनं च पृथग्गृहीतं सूत्रे इति भावः इति भाष्ये स्पष्टं। नाम भाष्यकारेण अयं सिद्धान्तः अथवा एषा स्पष्टता भाष्ये कृता वर्तते इति भावः। समीचीनं। ततः अग्रे कथयति, उदाहरणे प्रविशति, सुन्दरेति मूले पश्यन्तु, असूयायां नाम उदाह्रियते इति शेषः, असूयायां गम्यमानायाम् उदाहरणं कथयामः इति भावः। कथयति, सुन्दर सुन्दर वृथा ते सौन्दर्यम्। असूयया अहं तावान् सुन्दरः नास्मि इति, एवं खलु, तव सौन्दर्यमिदं व्यर्थं, किं वा साधयति सौन्दर्येण इति असूयया वदति। अहं तावान् सुन्दरः नास्मि इति अस्य असूया जायमाना वर्तते एतं प्रति, एतस्मै वा। तदेव कथयति, सौन्दर्यसमानस्य इदं वाक्यं, सौन्दर्यम् असमानस्य इदं वाक्यं, व्याख्याता कथयति, सौन्दर्यमसमानस्य नाम असमानस्य सौन्दर्यं, सौन्दर्यम् असमानस्य इदं वाक्यं, सौन्दर्यासमानस्य इति वा वक्तव्यं, नाम यस्य सौन्दर्यं तेन नाम यस्य अत्र आमन्त्रितत्वं वर्तते, नाम यस्य सम्बोधनं क्रियमाणं वर्तते, तेन सह सौन्दर्यं तुल्यं नास्ति। अतः तस्य कृते असूयया इदम् उच्यमानं वाक्यम् इति भावः। अतः अत्र वाक्यादेरामन्त्रितस्य इत्यनेन द्वित्वं भवति, सुन्दर सुन्दर वृथा ते सौन्दर्यं, सुन्दर सुन्दर, एवं तत्र भावाः भवन्ति अन्तः, मुखे अपि विकृतिम् उत्पाद्य सुन्दर सुन्दर वृथा ते सौन्दर्यम् इति वदन्ति खलु, तद्वत्। अग्रे सम्मतौ नाम उदाह्रियते इति शेषः, नाम सम्मत्यर्थे द्वितीयः अर्थः, तत्र असूयानन्तरं सम्मत्यर्थः दृश्यते खलु, अतः तस्मिन् अर्थे उदाह्रियते। कथयति, देवेति मूले उदाहरणं पश्यन्तु, देवदेव वन्द्योऽसि। अत्र सम्मतिर्वर्तते, सम्मत्यर्थः, सम्मतिः नाम तदेव समीचीना मतिः सम्मतिः,
सत्कारादिना तदेव कथयन्नस्ति अग्रे तव वन्दनं सम्मतम् इत्यर्थः। हे देव तव वन्दनं यद् वर्तते तत् सम्मतम् इत्यस्ति। नाम त्वं वन्दनीयोऽसि, त्वया तव वन्दनं कर्तव्यम्, अतः तादृशी सम्मतिः तत्र वर्तते, अतः द्वित्वं भवति। इदानीं कोपे उदाह्रियते। आं देवदेव इति गत उदाहरणे एतेन सूत्रेण द्वित्वं तावदेव। कोपे उदाह्रियते। अपि च सर्वत्र इदमपि अवधानं वयं कुर्वन्तः स्याम एव यत् आमन्त्रितस्य तत्रापि वाक्यस्य आदौ वर्तते आमन्त्रितं वर्तते, सम्बोधनवाचकं पदम् आमन्त्रितसंज्ञकं भवति सामन्त्रितम् इत्यनेन सूत्रेण। समीचीनं। कोपे उदाह्रियते दुर्विनीते इति मूले पश्यन्तु। दुर्विनीत इदानीं ज्ञास्यसि। कथयति क्रोधाविष्टस्य वाक्यं। क्रोधेन यः परिपूरितः वर्तते सः कथयन्नस्ति दुर्विनीतं प्रति। दुर्विनीत इदानीं ज्ञास्यसि। स्वस्य दुर्विनीतस्य व्यवहारस्य परिणामम् अधुना ज्ञास्यति। तिष्ठ, तव उपचारः भविष्यति इत्यादिकं क्वापि प्रवृत्तं तत्र। एवं रीत्या वाक्यादेः आमन्त्रितस्य द्वित्वम् एतेन सूत्रेण भवति। कथयति ज्ञास्यसि इति नाम दुर्विनयस्य फलम् इति शेषः। दुर्विनयः यः त्वया प्रकट्यमानः वर्तते तस्य नूनमेव फलं त्वया प्राप्स्यते इति भावः। एवं खलु इति कोपे उदाहृतम्। अग्रिमः अर्थः कः अस्ति? कुत्सनार्थः। मूले उक्तवान् कुत्सने अर्थात् उदाह्रियते इति शेषः। धानुष्कः वृथा ते धनु नैव सम्बोधनमस्ति खलु। धानुष्क वृथा ते धनुः। कथयति युद्धासमर्थं प्रति निन्देयम्। नाम सम्यक्तया धनुषा स्वकीयम् अलङ्करणं कृतवान्, युद्धभूमिं प्रति आगतवान्, एकं शरं चालयितुम् असमर्थः वर्तसे, किं प्रयोजनं तवादृशस्य धानुष्कस्य? धानुष्कः नाम धनुर्धर इति। धनुः तु धृतं, परन्तु युद्धे सामर्थ्यं नास्ति, अतः तस्य अत्र कुत्सनत्वं गम्यमानं वर्तते, नाम निन्दा अस्ति तस्य। वाक्यादेरामन्त्रितस्य इत्यादिनां द्वित्वं धानुष्क इत्यस्य। एवमेव भर्त्सनार्थे अग्रे उदाहरणं प्रस्तूयते। मूले पश्यन्तु। भर्त्सने व्याख्याता इङ्गितं करोति चोरेति। मूले पश्यन्तु। चोर घातयिष्यामि त्वाम्। कथयति चोरं प्रति अवाच्यवादोऽयं नाम वस्तुतः न वक्तव्यः, परन्तु चोरकर्मेव तादृशं वर्तते। दुष्टं कर्म करोति, धूर्तः, कस्यचित् हानिं जनयति। अतः प्रकृते भर्त्सनं वर्तते, तस्य तर्जनं। चोर घातयिष्यामि त्वां, तिष्ठ, तव हननमेव करिष्यामि इत्यर्थः। मारणमेव करिष्यामि, कारयिष्यामि वा इति इमानि उदाहरणानि अत्र भवन्ति। एतावांश्च विशेषः वाक्यादेरामन्त्रितस्य असूयासम्मतिकोपकुत्सनभर्त्सनेषु इति सूत्रगतः भवति। इदानीं वयम् अग्रिमं सूत्रम् अत्र पठामः। अग्रे सूत्रं भवति एकं बहुव्रीहिवत् इति। सूत्रे द्वे पदे भवतः। एकम् इति प्रथमान्तं पदं भवति, बहुव्रीहिवत् इति च अव्ययपदं भवति। सम्यक्। बहुव्रीहिवत्, बहुव्रीहेः इव बहुव्रीहिवत्
वतिप्रत्ययः अत्र वर्तते, तद्धितेषु पठितः अस्माभिः। अव्ययपदमिदम् उक्तमेव। वतिप्रत्ययान्तानि अव्ययानि भवन्ति शब्दस्वरूपाणि। एवं किल, प्रकृतेपि तदेव। किमुच्यते, यद्यपि द्वित्वप्रकरणे एव काचित् विशिष्टा व्यवस्था एषा वर्तते। नित्यवीप्सयोः एतेन द्वित्वं तु न क्रियते, परन्तु अतिदेशः अस्ति एषः। कृतद्वित्वस्य बहुव्रीहिवद्भावः क्रियते। एवं खलु, तदेव सूत्रार्थः द्रष्टव्यः। द्विरुक्त इति मूले पश्यन्तु। द्विरुक्तः एकशब्दः बहुव्रीहिवत् स्यात् इति। एवं खलु, द्विः उच्यते, यः एकशब्दः सः बहुव्रीहिवत् स्यात्। एकशब्दविषये इदमुच्यमानं वर्तते। द्वित्वं तु केन? यानि विधानानि अस्माभिः पूर्वं पठितानि, नित्यवीप्सयोः इत्यादिकम्। अस्तु, कथयति, द्विर्वचनं प्राप्तः इत्यर्थः। कः? यः एकशब्दः, तस्य बहुव्रीहिवद्भावः भवति। बहुव्रीहिवद्भावः भवति चेत् तर्हि बहुव्रीहिसमासं निमित्तीकृत्य यानि यानि कार्याणि प्रवर्तन्ते तानि तानि कार्याणि अत्रापि प्रवर्त्स्यन्ति इति भावः। नाम द्विरुक्तः एकशब्दः बहुव्रीहिवत् भवति इति द्विरुक्तः एकशब्दः कुतः गृहीतः? सूत्रे तु एकम् इत्येव वर्तते। द्विरुक्तः इति कुतः उक्तः? अत एव तदेव सर्वस्य द्वे इति अर्थः अपि अत्र प्रकरणवशात् लभ्यते। तदेव कथयति अग्रे, एतच्च प्रकरणात् लभ्यते। द्वित्वस्य प्रकरणम् अस्ति भोः इदम्, अतः तत्प्रकरणवशात् अत्र तस्य सम्प्राप्तिर्भवति इति भावः। एवं खलु, कथयति, वीप्सामात्रविषयमिदम् इति भाष्याच्च। नाम अयं विषयः वीप्सासम्बद्धः वर्तते तावदेव इति भाष्ये उक्तं वर्तते। अग्रे कथयति, तेनेति, मूले पश्यन्तु, तेन सुब्लोपपुंवद्भावौ इति कथयति। तेन नाम केन? बहुव्रीहिवत्वेन, बहुव्रीहिवद्भावः यः अत्र कृतः, तेन सुब्लोपपुंवद्भावौ सिद्ध्यति इत्यर्थः। नाम सुब्लोपः पुंवद्भावश्चापि सिद्ध्यति इति। सम्यक् कथयति, तत्र सुब्लोपमुदाहरति। नाम सुब्लोपस्य उदाहरणं प्रस्तौति इति। एकैकमिति, मूले पश्यन्तु, एकैकमक्षरम् इति कथयति। इह द्वयोरपि, मूले पश्यन्तु, इह द्वयोरपि सुपोर्लुकिकृते पुंवद् बहुव्रीहिवद्भावादेव प्रातिपदिकत्वात् समुदायात् सुप्। एकवद्भावः नाम तत्र द्वित्वं कृतम् एकशब्दस्य, एकम् एकम् इति लब्धं, तस्य बहुव्रीहिवद्भावः कृतः। सम्यक्, तदेव कथयति अग्रे। इहेति पश्यन्तु, अपि च सुब्लोपविषये वयं चर्चां कुर्वन्तः स्मः। सुब्लोपः अथवा सुब्लुक् बहुव्रीहौ अपि भवति इति वयं जानीमः। तद्वदत्रापि भविष्यति इति भावः। कथयति, एकैकम् इत्यत्र एकम् इत्यस्य द्विर्वचने सति एकम् एकम् इति स्थिते, एकमेकमिति लौकिकविग्रहः। अलौकिकविग्रहः कथम्? एकसु एकसु। उदाहरणं तु एकैकम् इति साधनीयम्। अक्षरमिति तस्य विशेषणत्वेन मूले प्रदत्तम्, एकैकम् अक्षरं। कथयति, समुदायात् सुवित्यन्वयः, नाम सुब्लुक् भवति, तदनन्तरं यथा पीताम्बर, एवं खलु,
इत्यादिषु अस्माभिः समुदायात् पुनः सुबुत्पत्तिः क्रियते तद्वत् प्रकृतेपि सुबुत्पत्तिः भवति इति भावः। समुदायात् सुवित्यन्वयः तच्च बहुव्रीहौ यथा भवति तद्वदत्रापि भवति इति भावः। अतः एकैका एक एक इत्यत्र च समासः वर्तते, नाम बहुव्रीहिवद्भावः जातः इति कृत्वा समासे तु संहिताकार्यम् अथवा संहिताश्रितं कार्यं नित्यं प्रवर्तते। एवं खलु। अतः तत्र वृद्धिः भवत्येव। एकैकम् इति सिद्ध्यत्येव, नाम एकैक इति मूलशब्दः सिद्ध्यत्येव, ततः सुबुत्पत्तिः भवति। सुपः स्थाने अम् पूर्वरूपं च विधाय एकैकम् इति रूपं सिद्धं भवति, यच्च अक्षरम् इत्यस्य विशेषणं भवति। सम्यक्। अतः एतत् कार्यार्थं बहुव्रीहिवद्भावः कर्तव्यः सुब्लोपार्थं। पुंवद्भावविषये तु अग्रे वक्ष्यते, तस्य उदाहरणम् अग्रे वक्ष्यते। तदेव उक्तम्। इह द्वयोः अपि सुपो लुकि कृते बहुव्रीहिवद्भावादेव प्रातिपदिकत्वात् समुदायात् सुविधि भावः। सम्यक्। अग्रे कथयति। व्याख्यातारं पश्यन्तु। ननु यत्र सङ्घाते पूर्वो भागः पदं तस्य चेद्भवति तर्हि समासस्य एव इति पूर्वं पठितमस्ति खलु अस्माभिः। क्व कृतद्धितसमासाश्च इत्यत्र समासग्रहणप्रपञ्चनवेलाय, समासग्रहणचारितार्थ्यवेलाय, समासग्रहणप्रयोजनकथनवेलाय। सम्यक्। नाम सङ्घाते नाम समूहे पूर्वो भागः पदं भवति तस्य चेत् भवति का प्रातिपदिकसंज्ञा, तर्हि समासस्य एव इति नियमेन समुदायस्य प्रातिपदिकत्वाभावात् समुदायः यः वर्तते एकम् एकम् इति तस्य तु प्रातिपदिकत्वं न भवति। कथम् इह सुपः लुक्, तर्हि सुपः लुक् कथं कृतः, कथं वा समुदायात् सुप्, अपि च समुदायात् अत्र सुप् कुतः विहितः इत्यतः आह बहुव्रीहिवद्भावादेव भोः न ज्ञायमानं वर्तते वा, स्पष्टं वदन् अस्मि। बहुव्रीहिवद्भावः जातः, बहुव्रीहिवद्भावः यदि जातः तर्हि सुपः लुगपि भविष्यति, समुदायादपि सुबुत्पत्तिः भविष्यति, अतः बहुव्रीहौ भवति। एवं खलु। तदेव बहुव्रीहिवद्भावादेव प्रातिपदिकत्वात् मूले उक्तं खलु, अतः प्रातिपदिकत्वम् अपि अस्य भवति कृतद्धितसमासाश्च इत्यनेन। एवं खलु। अतः अत्र सुब्लुक् भवति, समुदायाच्च सुबुत्पत्तिः भवति इति अग्रे कथयति। एतच्च सुपोर्लुकि इत्यत्र समुदायात् सुवित्यत्र च मध्यमणिन्यायेन अन्वेति। एतत् नाम किं, यत्र व्याख्यात्र यावान् भागः अस्याः पङ्क्तेः तत्र इङ्गितीकृतः वर्तते, कः स्थूलाक्षरैः, कः भागः बहुव्रीहिवद्भावादेव प्रातिपदिकत्वात् इति। एवं खलु। वनव तर्हि प्रकृते मूले पश्यन्तु, एषा समग्रा नाम अग्रिमा पङ्क्तिः या व्याख्यात्र उक्ता वर्तते तत्र मणिबन्धन्यायः यः उक्तः वर्तते तं बोधयामि। पश्यन्तु, आदौ इह इत्यतः आरभ्य पङ्क्तिं पठन्तु पुनः मूले। कथमस्ति पङ्क्तिः? इह द्वयोरपि सुपोर्लुकि कृते बहुव्रीहिवद्भावादेव प्रातिपदिकत्वात् समुदायात् सुप् इति खलु पङ्क्तिः वर्तते। तत्र व्याख्यात्र कियान् भागः इङ्गितीकृतः मूले पश्यन्तु, व्याख्यायां पश्यन्तु, बहुव्रीहिवद्भावादेव प्रातिपदिकत्वादिति। एतत् पङ्क्तौ क्व वर्तते? एतत् पङ्क्तौ इह द्वयोरपि सुपोर्लुकि कृते एतदनन्तरं बहुव्रीहिवद्भावादेव प्रातिपदिकत्वात् इति, प्रातिपदिकत्वादेव, अपि च प्रातिपदिकत्वात् समुदायात् सुप् इतः च पूर्वं वर्तते एतावान् भागः। कियान्? बहुव्रीहिवद्भावादेव प्रातिपदिकत्वात्। कथयति एतच्च नाम एतावान् विषयः सुपोर्लुकि इत्यत्र, नाम अस्मिन्नेव वाक्ये पूर्वम् उक्तं किं? सुपोर्लुकि
अस्मिन्नेव वाक्ये अनन्तरम् उक्तं किं पश्यन्तु व्याख्याता कथयति समुदायात् सुब् इत्यत्र च उक्तं खलु समुदायात् सुप् इत्यत्र च मध्यमणिन्यायेन अन्वेति यथा द्वयोः वस्तुनोः मध्ये मणिः स्थापितः सः मणिः प्रकाशते स्वप्रकाशेन च तत्र पूर्वतः विद्यमानं वस्तुमपि प्रकाशयति उत्तरतः विद्यमानं वस्तु अपि प्रकाशयति एकेन मणिना द्वयोः अपि प्रकाशनं भवति तद्वत् प्रकृतवाक्ये अपि बहुव्रीहिवद्भावात् एव बहुव्रीहिवद्भावादेव प्रातिपदिकत्वात् इति एतावान् भागः सुपोर्लुकि इत्यत्रापि सम्बध्यते समुदायात् सुप् इत्यत्रापि सम्बध्यते अर्थात् बहुव्रीहिवद्भावादेव प्रकृते एतत् कार्यद्वयं भवति किं सुपः लुक् अपि च समुदायात् सुपः उत्पत्तिः एकसु इति सु द्वयोः सुपोः लुक् पुनः एकैक इति समासानन्तरं पुनः सुबुत्पत्तिः अत्र बहुव्रीहिवद्भावकारणादेव सम्भवति इति अत्र विशेषः वर्तते व्याख्यातुः च पङ्क्तेः च अयम् आशयः वर्तते एवं खलु एतावदुक्त्वा अग्रे कथयति अथ पुंवत्वेपि उदाहरति अथ प्रायः अथ इति स्यात् प्रथ इति वद् दृश्यते परन्तु कश्चन लेखनदोषः अस्ति वा इति भाति किञ्चित् तत्र मुद्रणं लुप्तं वर्तते अ इति स्यात् इति चिन्तयामि अन्यथा पाठभेदः अत्र सकृत् द्रष्टव्यः स्यात् अस्तु अथ इति कथयामः चेदपि क्लेशो नास्ति कथयति अथ पुंवत्वेपि उदाहरति एकैकया आहूत्य इति बहुव्रीहौ अस्माभिः महती काचित् व्यवस्था पुंवद्भावसन्दर्भे दृष्टा पुंवद्भावविषयः तत्र पर्याप्ततया अस्माभिः लक्षितः एवं खलु अतः प्रकृते एकम् एकम् इत्यस्य द्वित्वानन्तरं पुंवद्भावः अपि दृश्यते तेन अन्यदपि रूपम् इष्टं सम्बध्यते किम् एकया आहूत्य अत्र एका इत्यस्य द्वित्वं क्रियते एका तृतीयान्तस्य द्वित्वं क्रियते तदेव कथयति व्याख्यातः एकया इत्यस्य द्विर्वचने सति एकया इति स्थिते बहुव्रीहिवत्वेन नाम बहुव्रीहिवद्भावः अत्र अतिदिश्यते तेन समुदायस्य प्रातिपदिकत्वात् सुबोलुकि नाम एकया अर्थात् एकाटा स्त्रीत्वस्य खलु इदम् उदाहरणम् अतः एका इति टावन्तात् अत्र टा प्रत्ययः तृतीयाविभक्तेः एकवचने एकाटा एवं खलु कथयति द्विर्वचने सति एकया इति स्थिते बहुव्रीहिवत्वेन समुदायस्य प्रातिपदिकत्वात् सुबोलुकि नाम टा इत्यनयोः द्वयोः लोपः भवति लुक् भवति कथयति पूर्वखण्डस्य पुंवत्वे च एवं खलु तत्र स्त्रियाः पुंवद्भाषितपुंसकादनौ समानाधिकरणे स्त्रियामपूर्णी प्रियादिषु इति बहुव्रीहिप्रकरणे अस्माभिः विस्तरेण पठितं खलु तेन पुंवद्भावः भवति समुदायात् पुनस्तृतीयोत्पत्तौ एकैकया इति रूपम् समुदायात् पुनः अत्र विभक्तेः उत्पत्तिः भवति ततः एकैकया इति च रूपं तत्र सिद्धं भवति सम्यक् एतदर्थं बहुव्रीहिवद्भावः अत्र कर्तव्यः इत्युच्यते सम्यक् अत्र सन्ति अन्येपि केचन विशेषाः तान् विशेषान् वयम् अग्रिमे पाठे पठिष्यामः अद्यतनपाठः तावत् अत्रैव उपसंह्रियते अत्रैव वयं मङ्गलं कुर्मः मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते एवञ्च द्विरुक्तप्रकरणस्यास्य अस्माकं क्रमे एषः द्वितीयः पाठः
सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।